अथ 53 सर्गः। धूम्राक्षम् निहतम् श्रुत्वा रावणो राक्षसेश्वरः क्रोधेन महताविष्टो निःश्वसन्नुरगो यथा दीर्घमुष्णम् विनिश्वस्य क्रोधेन कलुषीकृतः अब्रवीद्राक्षसम् क्रूरम् वज्रदंष्ट्रम् महाबलम् गच्छ त्वम् वीरनिर्याहि राक्षसैः परिवारितः जहि दाशरथिम् रामम् सुग्रीवम् वानरैः सह तथेत्युक्त्वा द्रुततरम् मायावी राक्षसेश्वरः निर्जगामबलैः सार्धम् बहुभिः परिवारितः नागैरश्वैः खरैरुष्ट्रैः संयुक्तः सुसमाहितः पताकाध्वजचित्रैश्च बहुभिः समलङ्कृतः ततो विचित्रकेयूरमुकुटेन विभूषितः तनुत्रम् समावृत्य सधनुर्निर्ययौ द्रुतम् पताकालङ्कृतम् दीप्तम् तप्तकाञ्चनभूषितम् रथम् प्रदक्षिणम् कृत्वा समारोहच्चमूपतिः ऋषिभिस्तोमरैश्चित्रैश्लक्ष्णैश्च मुसलैरपि भिन्दिपालैश्च चापैश्च शक्तिभिः पट्टिशैरपि खड्गैश्चक्रैर्गदाभिश्च निशितैश्च परश्वधैः पदातयश्च निर्यान्ति विविधाः शस्त्रपाणयः विचित्रवाससः सर्वे दीप्ता राक्षसपुङ्गवाः गजामहोत्कटाः शूलाश्चलन्त इव पर्वताः ते युद्धकुशलारूढाः स्तोमराङ्कुशपाणिभिः अन्ये लक्षणसंयुक्ताः शूरारूढा महाबलाः तद्राक्षसबलम् सर्वम् विप्रस्थितमशोभता प्रावृट्काले यथा मेघा नर्दमानाः सविद्युतः निःसृता दक्षिणद्वारादङ्गदो यत्र यूथपः तेषाम् निष्क्रममाणानामशुभम् समजायत आकाशाद्विखणात्तीव्रा उल्काश्चाभ्यपतंस्तदा वमन्तः पावकज्ज्वालाः शिवा घोरा ववाशिरे व्याहरन्तमृगाघोरा रक्षसाम् निधनम् तदा समापतन्तो योधास्तु प्रास्खलंस्तत्र दारुणम् एतानौत्पातिकान् दृष्ट्वा वज्रदंष्ट्रो महाबलः धैर्यमालम्ब्य तेजस्वी निर्जगामरणोत्सुकः तांस्तु विद्रवतो दृष्ट्वा वानराजितकाशिनः प्रणेदुः सुमहानादान् दिशः शब्देन पूरयन् ततः प्रवृत्तम् त्वमुलम् हरीणाम् राक्षसैः सह घोराणाम् भीमरूपाणामन्योन्यवधकाङ्क्षिणाम् निष्पतन्तो महोत्साहा भिन्नदेहशिरोधराः रुधिरोक्षितसर्वाङ्गान्यपतन् धरणीतले केचिदन्योन्यमासाद्य शूराः परिघबाहवः चिक्षुपुर्विविधान् शस्त्रान् समरेष्वनिवर्तिनः द्रुमाणाम् च शिलानाम् च शस्त्राणाम् चापि निःस्वनः श्रूयते सुमहांस्तत्र घोरो हृदयभेदनः रथनेमिस्वनस्तत्र धनुषश्चापि घोरवत् शङ्खभेरी मृदङ्गानाम् बभूव तुमुलस्वनः केचिदस्त्राणि सन्त्यज्य बाहुयुद्धमकुर्वत तलैश्च चरणैश्चापि मुष्टिभिश्च द्रुमैरपि जानुभिश्च हताः केचिद्भग्नदेहाश्च राक्षसाः शिलाभिश्चूर्णिताः केचिद्वानरैर्युद्धदुर्मदैः वज्रदंष्ट्रोभृशम् बाणैरणे वित्रासयन् हरीन् चचाललोकसंहारे पाशहस्त इवान्तकः बलवन्तोऽस्त्रविदुषो नानाप्रहरणारणे जघ्नुर्वानरसैन्यानि राक्षसाः क्रोधमूर्च्छिताः जघ्नेतान् राक्षसान् सर्वान् धृष्टो बालिसुतोरणे क्रोधेन द्विगुणाविष्टः संवर्तक इवानलः तान् राक्षसगणान् सर्वान् वृक्षमुद्यम्य वीर्यवान् अङ्गदः क्रोधताम् राक्षसिंहः क्षुद्रमृगानिव चकारकदनम् घोरम् शक्रतुल्यपराक्रमः अङ्गदाभिहतास्तत्र राक्षसा भीमविक्रमाः विभिन्नशिरसः पेतुर्निकृत्ता इव पादपाः रथैश्चित्रैर्ध्वजैरश्वैः शरीरैर्हरिरक्षसाम्
रुधिरौघेण सञ्छन्ना भूमिर्भयकरी तदा हारकेयूरवस्त्रैश्च शस्त्रैश्च समलङ्कृता भूमिर्भातिरणे तत्र शारदीव यथा निशा अङ्गदस्य च वेगेन तद्राक्षसबलम् महत् प्राकम्पत तदा तत्र पवनेनाम्बुदो यथा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 53 सर्गः।